श्री गणेशाय नमः। श्रीगणपतिस्तवः। ब्रह्मविष्णुमहेशावूचुः अजं निर्विकल्पं निराकारमेकं निरानन्दमद्वैतमानन्दपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुणातीतमाद्यं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुराधिं सुखाधिं युगाधिं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। रजोयोगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदा चिन्त्यरूपम् जगत्कारकं सर्वविद्यानिधानं परब्रह्मरूपं गणेशं नतास्मः। सदा सत्त्वयोगं मुदा क्रीडमानं सुरारिंहरं तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारं सदा विष्णुरूपं गणेशं नमामः। तमोयोगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुम् अनेकागमैः स्वं जनं बोधयन्तं सदा शर्वरूपं गणेशं नमामः। तमस्तोमहारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मपारम् मुनिज्ञानकारं विदुरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। निजैरोषधीस्तर्पयन्तं करोद्यैः सरौघान् कलाभिः सुधास्राविणीभिः दिनेशांशु संतापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः। प्रकाशस्वरूपं नभोवायुरूपं विकारादिहेतुं कलाकालभूतम् अनेकाक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः। प्रधानस्वरूपं महत्तत्त्वरूपं धरावारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपं जगद्धेतुभूतं सदा विश्वरूपं गणेशं नतास्मः। त्वदीये मनस्तापयेदं गिरियुग्मे जनो विघ्नसङ्घान्न पीडां लभेत। सत्सूर्यबिम्बे विशाले स्थितोऽयं। जनोद्वान्तपीडां कथं वा लभेत। वयं भ्रामितः सर्वथा ज्ञानयोगा दलब्धा तवाङ्घ्रिं बहून्वर्षपूगान्। इदानीमवाप्तास्तवैव प्रसादात् प्रपन्नान् सदा पाहि विश्वम्भराद्या। गणेश उवाच। इदं यः पठेत् प्रातरुत्थाय धीमान् त्रिसन्ध्यं सदा भक्तियुक्तो विशुद्धः सपुत्रान् श्रियं सर्वकामान् लभेत परब्रह्मरूपो भवेदन्तकाले। इति गणेशपुराणे उपासनाखण्डे त्रयोदशोऽध्याये श्रीगणपतिस्तवः సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి. ఓం శ్రీ గణేశాయ నమః అని కామెంట్ చేయండి.